इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। प्रशासनेन लोकसभायां 25,200तमवर्षीयं वक्फ संशोधन विधेयकं प्रस्तुतम्। अल्पसंख्यक कार्यमन्त्री किरेन रिजिजुः उक्तवान् यत् विधेयकस्य मुस्लिम जनानां सामाजिक प्रथाभिः आदानप्रदानं नैवास्ति। इदं केवलं वक्फ सम्पत्तिभिः सम्बद्धं वर्तते। रेलमन्त्री अश्विनी वैष्णवः अवदत् यत् सार्धैकवर्षावधौ सर्वेषु रेलस्थानकेषु पर्याप्तसंख्यकानि सीसीटीवी यन्त्राणि स्थापयन्ति। अमेरिकीय राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ अद्यारभ्य नूतनं शुल्कं क्रियान्वितं करिष्यति। इस्राएलदेशः गजाक्षेत्रे सैन्याभियानानां विस्तारणं कृत्वा बृहत्तमे स्तरे फिलिस्तीनीय जनान् सुरक्षितया विमोचयिष्यति। अपि च IPL इत्येतस्यां क्रिकेट मालिकायाम् अद्य बेंगलुरुनगरे रॉयल चैलेंजर्स बेंगलुरु दलस्य सामुख्यं गुजरात टाइटन्स दलेन साकं भविष्यति। अथ वार्ताः विस्तरेण। लोकसभायां संयुक्त संसदीय समित्या प्रस्तावितम् अस्य वर्षस्य वक्फ संशोधन विधेयकम् आलक्ष्य चर्चा प्रचलति। अस्य विधेयकस्य उद्देश्यं वक्फ सम्पत्ति प्रशासनस्य परिष्कारः, प्रौद्योगिकी संचालित प्रबन्धनस्य प्रवर्तनं, काठिन्यस्य निवारणं, पारदर्शितायाः सुनिश्चितीकरणं चास्ति। विधेयकम् उपस्थापयन् अल्पसंख्यक कार्यमन्त्री किरेन रिजिजुः अवदत् यत् संयुक्त संसदीय समितेः वक्फ विधेयकस्य समीक्षा भारतस्य इतिहासे सर्वाधिका विस्तृता अस्ति इति। सः स्पष्टीकृतवान् यत् विधेयकं वक्फ सम्पत्तिभिः सम्बद्धम् अस्ति, न तु धार्मिक प्रथाभिः उत वा मस्जिद प्रबन्धनेन। तथा च वक्फ संशोधनं सर्वसमावेशकं धर्मनिरपेक्षं च कर्तुम् इति लभ्यते। गवर्नमेंट किसी भी धार्मिक व्यवस्था को, किसी भी रिलीजियस इंस्टीट्यूशन कोई धार्मिक काम में हस्तक्षेप करने नहीं जा रहा है। ना ही वक्फ बोर्ड किसी धार्मिक स्थल की व्यवस्था में कोई भी तरीके से हाथ डालने का प्रावधान है, बिल्कुल नहीं है। ये वक्फ बोर्ड का जो प्रावधान किसी मस्जिद, किसी मंदिर, किसी धार्मिक स्थल का व्यवस्था का कोई लेना देना नहीं है। ये सिंपली एक प्रॉपर्टी का मैनेजमेंट का विषय है। मन्त्री अवदत् यत् विधेयकं सम्भावितम् अस्ति, न तु पूर्वान्वितम् इति। अपि च विधेः प्रयोजनं कस्यापि सम्पत्तीनाम् अभिग्रहणं नास्ति इति। सः इतोपि सूचितवान् यत् वर्तमानस्य विधेयकस्य अनुसारं वक्फ मण्डलेन विभिन्नेषु मुस्लिम सम्प्रदायानां महिलानां मुस्लिमेतराणां च प्रतिनिधित्वं भविष्यति इति। कुल मिलाकर के 97,27,772 याचिकाएं ऑनलाइन, फिजिकल, मेमोरेंडम के रूप में, रिक्वेस्ट के रूप में और सुझाव के रूप में पूरे तरह से सरकार ने देखा है। वो JPC के माध्यम से हो या डायरेक्ट दिया हो, हमने सब उसको देखा है। इससे बड़ा कभी भी, इससे ज्यादा संख्या में किसी भी बिल के ऊपर में लोगों का याचिकाएं नहीं आया आज तक। कुल मिलाकर के 284 डेलीगेशन ने अलग अलग समुदाय के जो स्टेक होल्डर्स है, उन्होंने कमेटी के सामने में अपने बात को रखा है, सुझाव भी दिया है। विगते वित्तीय वर्षे सर्वकारीय ई-मार्केट प्लेस जेम इत्येतस्य आंकिकीय क्रयणमञ्चस्य माध्यमेन 10 लक्षाधिकानि मानव संसाधनानि नियुक्तानि आसन्। GEM इत्यस्य उपलब्धिविषये मुख्य कार्यकारी अधिकारी अजय भादुः अवदत् यत् अयं मञ्चः आंकिकीय क्षमतानाम् उपयोगम् अकरोत्, तथा च प्रशासनस्य विभिन्नेषु स्तरेषु सर्वकारीय क्रेतृभिः अपेक्षिताः सर्वाः सेवाः प्राप्तुं वन स्टॉप शॉप रूपेण उद्भूतमस्ति। रेलमन्त्री अश्विनी वैष्णवः अवदत् यत् सार्धैकवर्षावधौ सर्वेषु रेलस्थानकेषु पर्याप्तसंख्यकानि CCTV यन्त्राणि स्थापयन्ते इति। प्रश्नकालावधौ पूरकप्रश्नानाम् उत्तरं दत्त्वा श्रीवैष्णवः अवदत् यत् देशस्य विभिन्नेषु भागेषु रेलस्थानकेषु CCTV यन्त्राणां स्थापनं प्रचलति इति। महिला सुरक्षा विषये मन्त्री अवदत् यत् भारतीय रेल संस्थया महिलानां सुरक्षायै अनेकाः उपायाः कृताः सन्ति इति। असौ अवदत् यत् रेल सुरक्षा बले 4.9% कर्मकराः महिलाः सन्ति इति।
बहुत सारे स्टेशंस में सीसीटीवी कैमरा लगाए गए हैं और वो लगातार आगे बढ़ाया जा रहा है। करीब करीब 1.5 साल के अंदर अंदर हर स्टेशन के अंदर सीसीटीवी कैमरा सफिशिएंट क्वांटिटी में लग जाएंगे। जो आरपीएफ का रोल है रेलवे प्रोटेक्शन फोर्स का, उसके बारे में मेंशन किया है। इसमें अब करीब 9.4% महिला कर्मचारी रेलवे की सुरक्षा बल में आ चुके हैं। मन्त्रिणा संसूचितं यत् पूर्वोत्तरं हिमाचल प्रदेशं केरलं च समेत्य प्रत्येकस्मिन् राज्ये वन्दे भारत रेल सेवा प्रदत्तास्ति। श्री वैष्णवः अवदत् यत् अस्मिन् वर्षे मार्च मासस्य 31 दिनाङ्कपर्यन्तं देशे 37,100 वन्दे भारत रेलयानानि प्रचलन्ति इति। सः अवदत् यत् भारतीय रेलमार्गः रेलयाने यात्रिभ्यः स्थानीय भोजनं प्रदातुं प्रयतमानः अस्ति इति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रिय शिक्षा नीतिः न केवलं परिष्कारः अपितु राष्ट्रस्य बौद्धिक पुनर्जागरणस्य प्रतिनिधित्वं करोति इति प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तम्। असौ उक्तवान् यत् एनईपी शिक्षायाः नवान्वेषणस्य च माध्यमेन आत्मनिर्भरस्य वैश्विक प्रतिस्पर्धात्मकस्य राष्ट्रस्य मार्गं प्रशस्तं करोति इति। गतदशके भारतस्य शिक्षाक्षेत्रे परिवर्तनं जातम् इति प्रकाश्यमन्तः शिक्षामन्त्रिणः धर्मेन्द्र प्रधानस्य लेखनं वार्तापत्रे निवेदयन् श्रीमोदी एतत् उक्तवान्। अमेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्पः इत्यसौ अद्य नूतनं शुल्कं क्रियान्वितं करिष्यति इति व्हाइट हाउस इत्यनेन दृढीकृतम्। व्हाइट हाउस इत्यस्य प्रवक्त्री करोलिन लेविट इत्येषा अकथयत् यत् ये देशाः अमेरिकादेशस्य वस्तूनां शुल्कं स्वीकुर्वन्ति तेभ्यः परस्परशुल्कं ट्रम्प इत्यस्य घोषणायाः अनन्तरं तत्क्षणमेव प्रवर्तयिष्यति, यदा तु वाहन आयातस्य 25% शुल्कं श्वः प्रवर्तयिष्यति इति। चिली देशस्य राष्ट्रपतिः ग्रेवियल बोरिक फोन्ट इत्येषः अद्य अवधानं दत्तवान् यत् बहुपक्षवादः जागतः अग्रे गन्तुं च प्रमुखः मार्गः अस्ति इति। चिली एंड इंडिया साइड बाय साइड इन द ग्लोबल साउथ इति विषये 53तमं सप्रू हाउस व्याख्यानम् अददता राष्ट्रपतिः फोन्ट इत्येषः अवदत् यत् चिली देशः भारतेन सह स्वस्य सहभागित्वस्य विस्तारं कर्तुम् इच्छति, यतो हि द्वैपाक्षिक सहयोगस्य विशालः अवकाशः अस्ति इति। केन्द्रेण 28,700 एकलव्य आदर्श आवासीय विद्यालयानां स्थापनायाः लक्ष्यं निर्धारितमस्ति, येन सम्पूर्णे देशे प्रायः 5.3 लक्षम् अनुसूचित जनजातीय छात्राः उपकृताः भविष्यन्ति। अद्यावधि सम्पूर्णे देशे आहत्य 21,700 विद्यालयाः अनुमोदिताः सन्ति, येषु 77,400 विद्यालयाः प्रचलन्ति इति कथ्यते। राज्यसभायां लिखिते प्रत्युत्तरे जनजातीय प्रकरणानां राज्यमन्त्री दुर्गादास उइकेवर्यः अवदत् यत् आदिवासीनां बालकानां कृते एकलव्य आदर्श आवासीय विद्यालयस्य केन्द्रीय क्षेत्र योजना 19-18-2000 तमवर्षयोः आरब्धा इति। सः अवदत् यत् अस्याः योजनायाः अन्तर्गतं प्रशासनेन प्रत्येकस्मिन् खण्डे एकम् एकलव्य आदर्श आवासीय विद्यालयं स्थापयितुं निर्णयः कृतः, यत्र 50% अनुसूचित जनजाति जनाः न्यूनातिन्यूनं 20,000 आदिवासिनः च सन्ति। मन्त्रिबलं प्रदत्तवान् यत् प्रशासनम् अन्यासां प्रशासकीय संस्थानानां सहयोगेन आदिवासी छात्राणां कृते आंकिकीय कौशलाधारित शिक्षां प्रदातुम् अनेकान् उपक्रमान् कार्यान्वयति। आईपीएल इत्येतस्यां क्रिकेट मालिकायाम् अद्य बेंगलुरु नगरे रॉयल चैलेंजर्स बेंगलुरु दलस्य साम्मुख्यं गुजरात टाइटन्स दलेन साकं सायंकाले बेंगलुरु नगरस्य एम चिन्नास्वामी क्रिकेट क्रीडाङ्गणे भविष्यति। स्पर्धायाः प्रसारणं 7:30 भविष्यति। अपरत्र ह्यः पंजाब किंग्स दलेन लखनऊ नगरे एकाना क्रिकेट क्रीडाङ्गणे लखनऊ सुपर जायंट्स दलं 8 स्तोभैः पराभूतम् इति वार्ताः।